वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एषा अस्ति सप्तदशी कक्ष्या, सप्तदशं सत्रम् अस्ति। अस्मिन् सत्रे अपि केषाञ्चित् प्रयोगाणां विषये परिशीलनं कुर्मः। शुद्धिकौमुदी पुस्तके 65तमं पृष्ठम्। तत्र अस्ति अन्यतमशब्दविषये चिन्तनं कृतमस्ति पूर्वतने सत्रे। अनन्तरं वाक्यमस्ति अत्र चिकित्सार्थं धनं न स्वीक्रियते। एवं काचित् व्यवस्था अस्ति। चिकित्सां कुर्वन्ति किन्तु शुल्कं न गृह्णन्ति। तस्मिन् अवसरे वाक्यप्रयोगः क्रियते, अत्र उचिता चिकित्सा क्रियते। उचिता चिकित्सा अत्र इति। अत्र उचितशब्दः अस्थाने। उचितशब्दः अस्ति एव संस्कृते, किन्तु अर्थः भिन्नः। अत्र किं वक्तव्यं? चिकित्सा क्रियते किन्तु शुल्कं न स्वीक्रियते। तमेव अर्थं वक्तुं यदि इच्छामः तर्हि उचितशब्दस्य प्रयोगः न करणीयः। अत्र निःशुल्का चिकित्सा क्रियते। निःशुल्का चिकित्सा एवं प्रयोगः करणीयः। उचितशब्दः अस्ति किन्तु अर्थः भिन्नः। उचितशब्दः योग्यः, अर्हः इत्यादीन् अर्थान् बोधयति। ते च अर्थाः अत्र न अपेक्षिताः। शुल्कं विना या चिकित्सा सा भवति निःशुल्का। अस्माकं कार्यकर्तारः अपि वदन्ति, वयं सम्भाषणशिबिरं सञ्चालयामः। तद्विषये वदन्ति, सम्भाषणशिबिरं तु उचितम्। इत्युक्ते उचितं सम्भाषणशिबिरं क्रियते। कस्मिन् अर्थे वदन्तः सन्ति? निःशुल्कम् इत्यर्थे। कश्चन प्रश्नं पृच्छति, सम्भाषणशिबिरस्य निमित्तं कियत् शुल्कं दातव्यम् इति। एषः उत्तरं वदति, शिबिरस्य शुल्कं किमपि नास्ति, उचितं सम्भाषणशिबिरम्, उचितः वर्गः। एतादृशाः प्रयोगाः क्रियमाणाः श्रूयन्ते, किन्तु तादृशः प्रयोगः अयोग्यः भवति। सम्भाषणशिबिरे उचितं शिक्षणं भवति। कः अर्थः? योग्यं शिक्षणं भवति। शुल्कं न स्वीक्रियते इत्यर्थे तथा प्रयोगः दोषाय। अतः सम्भाषणशिबिरे निःशुल्का कक्ष्या भवति। निःशुल्कं, तस्य निःशुल्कशब्दस्य प्रयोगः करणीयः। अनन्तरमस्ति एषः धनिकः उदारी अस्ति। वयं भिन्नभिन्नकार्यक्रमाणां निमित्तं धनसङ्ग्रहार्थं गच्छामः। कुत्र कुत्र गन्तव्यम् इति यदा प्रश्नः भवति, कश्चन कार्यकर्ता वदति, समीपे एव कश्चन धनिकः अस्ति, सः महान् उदारी अस्ति, तस्य समीपं गच्छामः। एतद्वाक्यमस्ति, एषः धनिकः उदारी अस्ति। उदारी इति शब्दः अपशब्दः। किं वक्तव्यं तर्हि? एषः धनिकः उदारः अस्ति। उदारः धनिकः इति प्रयोक्तव्यम्।
उदारः स्वयं धर्मीपरः। औदार्यगुणवान् यः अस्ति सः स्वयं उदारः भवति। अतः उदारः इति शब्दः एव औदार्यगुणसहितं बोधयति। अतः सः धर्मीपरः भवति। औदार्यवान् इत्यर्थः। अतः तस्य धर्मीपरतां गमयितुम् अन्यः मतुबर्थकः प्रत्ययः न आवश्यकः। उदारः इति कथनेनैव तस्मिन् औदार्यम् अस्ति, सः औदार्यसहितः अस्ति इति उक्तम् अभवत्। पुनः तत्र इनि प्रत्ययं योजयित्वा उदारी इति तथा कथनं तु न आवश्यकम्। एषः स्वयं उदारः। श्रीरामचन्द्रः अत्यन्तम् उदारः आसीत्, तथा कथनं पर्याप्तं। पुनः उदारी इति न वक्तव्यम्। कथ्यते चेत् दोषः भवति। अग्रे अस्ति, यदि सर्वाणि घटकानि सम्यक् कार्यं कुर्वन्ति तर्हि संस्था वर्धते। काचित् संस्था अस्ति, तस्याः संस्थायाः अनेकाः शाखाः सन्ति, बहवः अवयवाः सन्ति। तस्मिन् अर्थे प्रयोगः क्रियते यदि सर्वेपि अवयवाः इत्यर्थे। यदि सर्वाणि अपि घटकानि सम्यक् कार्यं कुर्वन्ति तर्हि संस्था वर्धते। एतादृशः प्रयोगः श्रूयते। अस्माकं संस्थायाः 25 घटकानि सन्ति अस्मिन् राज्ये। तानि सर्वाणि घटकानि यदि सम्यक् कार्यं कुर्वन्ति संस्कृतकार्यं सम्यक् वर्धते इति प्रयोगः श्रूयते। चिन्ता करणीया नास्ति। घटकानि इति प्रयोगः न दोषाय। अतः अत्र प्रयुक्तं सर्वमपि वाक्यं दोषपूर्णमेव इति चिन्तनीयं नास्ति। घटकानि इति प्रयोगः न दोषाय। शब्दान्तरमपि प्रयोक्तुं शक्यम्। यूनिट् इत्यर्थं ज्ञापयितुम् अयं शब्दः प्रयुज्यते। तर्हि घटकम् इति अर्थं, घटशब्दस्य अर्थं वयं जानीमः एव, कुम्भः अस्ति घटः। एवं सति घटकम् इति शब्दः कथमत्र आगतः इति प्रश्नः भवति चेत् सूत्रघटकं पदम् इत्यादयः प्रयोगाः श्रूयन्ते शास्त्रेषु। किमपि एकं सूत्रमस्ति, तत्र कति शब्दाः सन्ति? 5 शब्दाः सन्ति। इदं सूत्रं 5 शब्दघटितं सूत्रम् अस्ति। सूत्रस्य घटकानि सन्ति एतानि पदानि। एवं प्रयोगः शास्त्रेषु अपि श्रूयते। अत्र घटकपदस्य सम्बन्धकल्पनम् अङ्गम् इत्यादयः अर्थाः। तस्मात् घटकपदं परम्परया यूनिट् इति अर्थं बोधयितुम् अर्हति। वयं यदा वदामः अस्माकं संस्थायाः 25 घटकानि सन्ति इति वदामश्चेदपि सः घटकशब्दः अङ्गम् इति अर्थं बोधयितुं शक्नोति। अतः तस्मात् कारणात् वयम् अस्माकं संस्कृतभारत्याः 30 घटकानि सन्ति इत्यादि प्रयोगान् कुर्मः चेत् न दोषाय। यदि एतेन पदेन न तुष्टिः तर्हि पदान्तरं प्रयुज्यतां नाम। एतस्य पदस्य प्रयोगेण मम तृप्तिः न भवति,
इति यदि कश्चित् चिन्तयते तर्हि अन्यं शब्दम् अन्यत् पदं स्वीकरोतु नाम सः। अग्रिमं वाक्यमस्ति, किञ्चित् जागरूकतया श्रोतव्यम्। बहूनां विप्रतिपत्तिः भवितुम् अर्हति एव। शुद्धिकौमुदी पुस्तके 66तमं पृष्ठं प्रथमं वाक्यमस्ति, एतस्य पुस्तकस्य मुद्रणाय उत्तमस्य कर्गजस्य उपयोगः कृतः। कर्गजस्य उपयोगः कृतः अस्ति। कर्गजः इत्येतस्य परिहारः वरं कागदस्य इति प्रयोगः उचितः। ज्ञायते मया देशे अनेकेषु राज्येषु कर्गजम् इति शब्दस्य प्रयोगः क्रियमाणः अस्ति, किन्तु ग्रन्थकारः अभिप्रैति तस्य शब्दस्य प्रयोगस्य परिहारः वरं न करणीयः इति न वदति सः, तस्य परिहारः वरं। तर्हि कस्य शब्दस्य प्रयोगः करणीयः? कागदम् इति शब्दः अस्ति, कागदशब्दस्य प्रयोगः उचितः। किमर्थम् इति चेत् कर्गजशब्दस्य प्रयोगः बहुत्र क्रियमाणः दृश्यते, किन्तु तस्य व्युत्पत्तिः का इति न ज्ञायते। कस्मिन्नपि कोशे कर्गजशब्दस्य व्युत्पत्तिः दर्शिता नास्ति। अस्माकं दृष्टिपथं तु न आगता। तस्मात् कारणात् किं वक्तव्यम् इति चेत् पेपर् इत्यर्थः बोधयितुम् इष्टः। तस्मिन् अर्थे कागदशब्दस्य प्रयोगः वरम्। स च शब्दः प्रयुक्तपूर्वः। कागदम् इति यः शब्दः अस्ति तस्य शब्दस्य प्रयोगः पूर्वमपि कृतः अस्ति। प्रकृतिप्रत्ययादि विवेकयुक्तः च। अत्र का प्रकृतिः कः प्रत्ययः इति विवेचनमपि कृतं दृश्यते। कागः नाम कागवर्णः मस्यादिः, मसि इंक् शायि इति यद्वदामः, मस्यादिः दीयते अत्र। कश्चन किमपि लिखति इत्युक्ते किं करोति सः? लेखन्या मशीन् ततः स्वीकृत्य अत्र निदधाति। तस्मात् कारणादेव कागः नाम कागवर्णः मस्यादिः दीयते अत्र इति विग्रहः। तस्मात् कारणात् कागदम् इति सिद्धम् अभवत्। प्राचीनः प्रयोगः अपि दृश्यते। प्रयोगः यथा भूर्जे वा वसने रक्ते क्षौमे वा तालपत्रके कागदे वाष्टगन्धेन इति इत्यादि मन्त्रकल्पद्रुम नामके ग्रन्थे प्रयोगः कृतः दृश्यते। तस्मात् कारणात् प्राचीनः प्रयोगः शिष्टः प्रयोगः दृश्यते। एतस्मात् कारणात् वयं कागदशब्दस्य प्रयोगं कर्तुं शक्नुमः। कर्गजशब्दस्य प्रयोगः कृतः चेत् व्युत्पत्तिप्रदर्शनं न शक्यम्। कश्चन यदि पृच्छति कर्गजशब्दस्य का व्युत्पत्तिः, वयं वक्तुं न शक्नुमः। कागदशब्दस्य प्रयोगं कुर्मः चेत् भवतां मातृभाषायां यथा कन्नडभाषायां कागदशब्दः अस्ति एव, तमेव शब्दं स्वीकृतवान् खलु इति कश्चन पृच्छति चेत् न, अयं शब्दः संस्कृतशब्दः व्युत्पत्तिरपि दर्शयितुं शक्यते इति। कागः नाम कागवर्णः मस्यादिः दीयते अत्र इति कागदम् इति अहं व्युत्पत्तिमपि दर्शयितुं शक्नोमि। तस्मात् कारणात्
कागदशब्दस्य प्रयोगः एव वरम्। अग्रिमं वाक्यमस्ति। कश्चन वर्गः आयोजितः अस्ति, वर्गनिमित्तं बहवः आगताः सन्ति, तान् उद्दिश्य वयं वदन्तः स्मः, अत्र सर्वाणि सौविध्यानि सन्ति, बहिः न गन्तव्यं, सर्वैः अत्रैव स्थातव्यं। किमर्थम् इति चेत् अत्र सर्वाणि सौविध्यानि सन्ति। अत्र आनुकूल्यानि इति शब्दः शब्दान्तरं वा प्रयोक्तव्यम्। सौविध्यं सौविध्यानि इति प्रयोगः न करणीयः इति वदन्नस्ति ग्रन्थकारः। किमर्थम् इति चेत् सौविध्यशब्दं प्रथमं चिन्तयामः। शोभना, विधा, सुविधा, ततः स्वार्थे ह्यञ् प्रत्यये कृते सति सौविध्यम् इति रूपस्य सिद्धिः भवति। तर्हि विधा नाम का इति चेत् विधा नाम प्रकारः। अत्र प्रकारार्थस्य न कोऽपि सम्बन्धः। सर्वं सौविध्यमस्ति इति उच्यते किल, सर्वे प्रकाराः सन्ति इति कथयितुं न इष्टम्। अतः प्रकारार्थस्य न कोऽपि सम्बन्धः। अतः अस्थाने एतस्य शब्दस्य प्रयोगः। आनुकूल्यम् इति प्रयोगः, सौलभ्यम् इति प्रयोगः वा अत्र औचित्यम् आवहति। किं वक्तव्यं? बहिः न गन्तव्यं। किमर्थमिति चेत् अत्र सर्वाणि आनुकूल्यानि सन्ति, अथवा सर्वाणि सौलभ्यानि सन्ति इति प्रयोगः वरम् इति ग्रन्थकारस्य आशयः। अथवा शिष्टप्रयोगः यदि कोऽपि स्यात्, शिष्टप्रयोगः यदि कोऽपि स्यात् तर्हि इत्थं तस्य समर्थनं शक्यम्। सुकरतया विधत्ते इति सुविधः। प्रथमं सुविधशब्दः सम्पाद्यते। सुकरतया विधत्ते इति सुविधः। आतश्च उपसर्गे इति कः कप्रत्ययः। सुविधस्य भावः सौविध्यम्। प्रथमं सुविधशब्दं सम्पाद्य अनन्तरं सुविधस्य भावः सौविध्यम् इति कष्टेन साधनीयं भवति। स्थितस्य गतिः दर्शिता, अत्र स्थितस्य गतिः दर्शिता अस्ति। पूर्वमपि उक्तमासीत् स्थितस्य गतिः चिन्तनीया इति। प्रयोगः स्थितः अस्ति, काचित् गतिः दर्शनीया, तस्मात् कारणात् स्थितस्य गतिः दर्शिता अत्र। तथापि आनुकूल्यशब्दस्य प्रयोगः एव वरम् इत्यत्रैव नैर्भर्यम् अस्माकं नाम ग्रन्थकारस्य हेगडे महोदयस्य एषः आशयः अस्ति। मम अस्य अन्यदपि किञ्चित् चिन्तनमस्ति। यद्यपि सौविध्यशब्दः न, तस्मिन्नेव अर्थे संविधा इति शब्दस्य प्रयोगः अस्ति। कालिदासकवेः रघुवंशमहाकाव्ये प्रथमसर्गे एव एतस्य शब्दस्य प्रयोगः अस्ति। दिलीपः सपत्नीकः यदा वसिष्ठस्य आश्रमं गच्छति, तस्य निवासार्थं वसिष्ठः व्यवस्थां कल्पयति। तदवसरे कालिदासः एवं लिखति, सत्यामपि तपःसिद्धौ नियमापेक्षया मुनिः कल्पवित् कल्पयामास
वन्यामेवास्य संविधाम्। वसिष्ठः दिलीपस्य निमित्तं वन्यामेव संविधां कल्पितवान्। कः अर्थः? संविधा नाम सौलभ्यम् इत्येव, आनुकूल्यम् इत्येव। महाराजस्य निमित्तमपि सः वन्यामेव संविधां कल्पितवान्। अतः अत्र सौविध्यम् अथवा सौलभ्यम् इत्यर्थे संविधा शब्दस्य प्रयोगः अस्ति। मल्लिनाथः स्वव्याख्याने तद्विषये लिखति संविधीयते अनया इति संविधा। संविधा शब्दस्य व्युत्पत्तिः दर्शिता अस्ति। तर्हि सुष्ठु विधीयते अनया इति सुविधा भवितुमर्हति। तथा कल्पितं चेत् अनन्तरं शनि प्रत्ययं कृत्वा सौविध्यम् इति साधयितुं शक्नुमः। अतः सौविध्यम् अत्र सौविध्यानि इति अपि प्रयोगः भवितुमर्हति इति अस्य जनस्य आशयः। किन्तु ग्रन्थकारस्य आशयस्तु अस्ति अत्र आनुकूल्यशब्दस्य प्रयोगः एव वरम् इति वदति सः। भवतु नाम अग्रे पश्यामः। अनन्तरं वाक्यमस्ति ग्रामान्तरप्रदेशे मम गृहम् अस्ति। कस्मिन् अर्थे एतस्य वाक्यस्य प्रयोगः क्रियते इति चेत् महत् बेङ्गळूरुनगरम् अस्ति। नगरं परितः बहिः केचन ग्रामाः सन्ति, शताधिकाः ग्रामाः सन्ति। सः जनः महानगरे न निवसति। नगरात् महानगरात् बहिः कुत्रापि ग्रामे निवसति। सः वदन् अस्ति मम गृहं महानगरे नास्ति, ग्रामान्तरप्रदेशे मम गृहमस्ति। एतादृशवाक्यप्रयोगः श्रूयते। ग्रामान्तरप्रदेशे इति प्रयोगः अयुक्तः। ग्रामप्रदेशे इति अमुक ग्रामजनपदे कस्यचित् नगरस्य नाम वक्तव्यम्। आनेकल् इति बेङ्गळूरु समीपे अस्ति। आनेकल् ग्रामजनपदे एवं किमपि वक्तव्यं भवति। किमर्थम् इति चेत् ग्रामान्तरशब्दः अस्ति संस्कृते। अन्यः ग्रामः ग्रामान्तरं, ग्रामान्तरं भवति अन्यः ग्रामः। अन्यस्मिन् ग्रामे वसामि इत्यर्थः अत्र न विवक्षितः। किं वक्तुमिच्छति सः इति चेत् केषाञ्चित् महानगराणां नाम्ना एव जनपदाः नाम जिल्लापदवाच्याः अपि भवन्ति। तादृशे वसन् कश्चित् उपर्युक्तं वचनं वदति। अतः अत्र ग्रामान्तरशब्दः परिहरणीयः। तत्र जिल्लाक्षेत्रं सूचयितुं समुचितं पदान्तरं प्रयोक्तव्यम्। सरलम् उदाहरणान्तरं वदामि, इतोपि स्पष्टं भवेत्। संस्कृतभारत्याः बेङ्गळूरु महानगरस्य एका शाखा अस्ति। ग्रामप्रदेशाः सन्ति तत्र। तर्हि बेङ्गळूरु ग्रामान्तरेपि एका शाखा अस्ति। एवं प्रयोगः क्रियते। जनपदद्वयं, बेङ्गळूरुनगरम् इति एकः जनपदः, बेङ्गळूरु ग्रामान्तरमिति अन्यः जनपदः। एवं प्रयोगः क्रियते। किन्तु तथा प्रयोगः न करणीयः। बेङ्गळूरु महानगरम् इति एकः जनपदः। तर्हि किं वक्तव्यं? बेङ्गळूरु ग्रामप्रदेशः। तथा किमपि शब्दान्तरं चिन्तनीयं। बेङ्गळूरु ग्रामान्तरम् इत्येव कश्चन जनपदः, तथा प्रयोगः न करणीयः एतस्य शब्दस्य विषये। तद् जिल्लाक्षेत्रं सूचयितुं
समुचितं पदान्तरं प्रयोक्तव्यम्। बेङ्गळूरुग्रामजनपदः इत्यपि वक्तुं शक्नुयाम कदाचित्। बेङ्गळूरुमहानगरजनपदः, बेङ्गळूरुग्रामजनपदः इत्यपि वक्तुं शक्येत। किञ्चित् चिन्तनं करणीयम्। एवं तु बेङ्गळूरुमहानगरजनपदः, बेङ्गळूरुग्रामान्तरजनपदः एवं प्रयोगः न करणीयः इति तात्पर्यम्। अग्रिमं वाक्यमस्ति, येन सम्मानम् अवमानञ्च समानतया दृश्यते सः समदर्शी। समदर्शी कश्चन अस्ति, स्थितप्रज्ञः कश्चन अस्ति। सः किं करोति इति चेत् सर्वमपि समानतया पश्यति। तस्य विषये वाक्यम् उच्यते, येन सम्मानम् अवमानञ्च समानतया दृश्यते सः समदर्शी। दोषपूर्णं वाक्यमस्ति। सम्मानः अवमानः च समानतया येन दृश्यते सः समदर्शी। पुल्लिङ्गशब्दस्य प्रयोगः करणीयः। सम्मानः अवमानः च। किमर्थम् इति चेत् सम्मान अवमान शब्दौ पुल्लिङ्गौ एव, पुल्लिङ्गशब्दौ एव स्तः। गर्वोऽभिमानोऽहङ्कारः इति अमरकोशः अत्र प्रमाणम्। गर्वः, अभिमानः, अहङ्कारः त्रयः अपि पुल्लिङ्गाः शब्दाः सन्ति। सम्मान अवमानयोः, एकः शब्दः सम्मानशब्दः, अन्यः अवमानशब्दः। सम्मान अवमानयोः उपसर्गभेदः, प्रत्ययः तु समानः एव। एकत्र सम् इति उपसर्गः, अन्यत्र अव इति उपसर्गः, उपसर्गभेदः। अनयोः एव अर्थयोः सम्माननम् अवमाननम् इति ल्युडन्तरूपमपि अस्ति। ल्युडन्तञ्च नपुंसकम्। अतः अस्माकं सौलभ्यं सिद्धम् अभवत्। अत्र प्रयोगं कुर्मः, पुल्लिङ्गशब्दो वा नपुंसकलिङ्गशब्दो वा कदाचित् न ज्ञायते, दोषः भवितुमर्हति। एवं स्थितिरस्ति चेत् वयं सम्माननम् अवमाननम् इति ल्युडन्तं रूपं प्रयुञ्ज्महे नपुंसकत्वेनैव। तत्र तु अस्माकं सम्माननः अवमाननः इति तु संशयः न भवति। सुखेन सम्माननम् अवमाननम् इति लुडन्तस्य नपुंसकलिङ्गरूपस्य प्रयोगं कर्तुं शक्नुमः। येन अस्माकं दोषशङ्का अपि अपगता भवति। लुडन्तञ्च नपुंसकम्। अपमानशब्दः अपि कश्चन अस्ति। यथा अवमानशब्दः अस्ति, तद्वदेव अपमानशब्दः अस्ति। उपसर्गभेदः, एकत्र अव इति उपसर्गः, अन्यत्र अप इति उपसर्गः। अर्थः अवमानः इत्येव अर्थः तस्यापि, अपमानशब्दस्यापि स एव अर्थः। उपसर्गभेदः केवलम्। अग्रिमं वाक्यमस्ति, भारतम् इदम् एकम्। भारतस्य ऐक्यं स्मारयितुम् इच्छामः वयं। तदर्थं भाषणावसरे वदामः, भारतम् इदम् एकम्। अत्र विघटनं कदापि न भवेत्। केनापि कारणेन, जातिनिमित्तेन वा, राज्यनिमित्तेन वा, भाषानिमित्तेन वा विघटनं न भवेत्। भारतम् इति तु एकमेव इति वाक्यप्रयोगः कदाचित् श्रूयते। भारतम् इदम् अखण्डम् इति प्रयोक्तव्यम्। उचितः प्रयोगः भारतम् इदम् एकं न, भारतम् इदम् अखण्डम् इति उचितः प्रयोगः। किमर्थम् इति चेत् एकम् इति पदम् एकत्वं द्योतयति। एकत्वसङ्ख्याविशिष्टत्वं तद् द्योतयति।
तन्नाम द्वित्वादिकं निवारयति। भारतम् एकम् इत्युक्ते तत्र द्वित्वस्य निवारणम् अभिप्रेतं नास्ति। भारतस्य एकत्वं तु स्वतः सिद्धमस्ति। भारतपदवाच्यं तु एकमेव अस्ति इति तु स्वतः सिद्धमेव अस्ति। प्रकृतवाक्ये अखण्डत्वं हि विवक्षितं, न तु एकत्वम्। यः एतद् वाक्यं वदन्नस्ति, भारतम् एकमस्ति इति वदन्नस्ति, तस्य विवक्षा का अस्ति इति चेत् भारतस्य अखण्डत्वं सः बोधयितुम् इच्छति। तस्मात् कारणात् एकशब्दस्य अखण्डार्थप्रतिपादकत्वं कुत्रापि न दृष्टचरम्। एकम् इति वदति चेत् अखण्डम् इति अर्थः सिद्ध्यति इति कुत्रापि दृष्टं नास्ति। भारतम् इदम् अखण्डम् इति प्रयोगः एव उचितः। मातृभाषा प्रयोगादि कारणतः एतादृशाः दोषाः सम्भवन्ति। अस्माकं मातृभाषायां तथा प्रयोगः क्रियमाणः स्यात्, तद् अनुसृत्य वयमपि कुर्वन्तः स्याम कदाचित्। तस्य परिहारः वरं भारतमिदम् अखण्डम्, अखण्डं राष्ट्रं, तथा अस्माभिः प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति, पंडिताः भवन्तः कुत्र, पामराः वयं कुत्र। भवताम् अस्माकं च मध्ये महत् अन्तरमस्ति, महान् भेदः दर्शनीयः अस्ति। तदर्थम् अहम् एतादृशवाक्यस्य प्रयोगं कुर्वन् अस्मि। पंडिताः भवन्तः कुत्र, पामराः वयं कुत्र इति वाक्यप्रयोगं कुर्वन् अस्ति। ग्रन्थकारः लिखति, भवन्तः क्व, वयं क्व इति प्रयोगः एव उचितः स्यात्। कुत्र इत्यर्थे एव क्व इत्यस्य अव्ययस्य प्रयोगः। तथापि अत्र कुत्र इति अव्ययं परित्यज्य क्व इत्यस्य प्रयोगः एव उचितः स्यात्। किमर्थम् इति चेत् महदन्तरं यदा द्योतयितुम् इष्यते तदा उभौ क्वौ प्रयुज्येते, उभौ क्व शब्दौ प्रयुज्येते कदा महत् किमपि अन्तरं दर्शनीयमस्ति। महान् विद्वान् अस्ति, तस्य महत् ज्ञानमस्ति, वदामि कदाचित् सः महाशयः क्व, अहं क्व, इत्युक्ते आवयोर्मध्ये ज्ञाने महत् अन्तरमस्ति इति ज्ञापयितुम् इच्छामि। तस्मिन् अर्थे क्व शब्दस्य प्रयोगः क्रियते। तथा च वचनं द्वौ कौ महदन्तरं सूचयतः। द्वौ कौ यदि भवतः तर्हि महत् अन्तरमस्ति इत्यर्थः। प्राचीनप्रयोगः यथा क्व सूर्यप्रभवो वंशः क्व चाल्पविषया मतिः। कालिदासः रघुवंशमहाकाव्ये आरम्भे एव लिखति, सूर्यप्रभवः वंशः क्व, मम मतिः क्व। मम मतिः कीदृशी इति चेत् अल्पविषया मम मतिः, एषा क्व, सूर्यप्रभवः वंशः क्व। तर्हि अनयोर्मध्ये महत् अन्तरम्। समीपमपि आगन्तुं नार्हतः एतौ द्वौ विषयौ, महत् अन्तरमस्ति। द्वितीयम् उदाहरणमस्ति, क्व वयं क्व परोक्षमन्मथः जनाः। अभिज्ञानशाकुन्तलनाटके कालिदासस्य अन्यः प्रयोगः एतादृशः दर्शितः अस्ति। एतस्मिन्नेव अर्थे द्वयोः कुत्र इति पदयोः प्रयोगः न दृष्टपूर्वः। अतः एव चारुदेवशास्त्रिणः वदन्ति, द्वौ
कौ महदन्तरं सूचयतः इति। अलङ्कारशास्त्रेपि विषमालङ्कारः इति कश्चन अलङ्कारः अस्ति। विषमं वर्ण्यते यत्र घटन अननुरूपयोः, सर्वथा अननुरूपे द्वे घटने स्तः, तयोः वर्णनं क्रियते चेत् मध्ये महत् अन्तरं दर्श्यते चेत् विषमालङ्कारः। उदाहरणं वदति, क्वेयं शिरीष मृद्वङ्गी क्वतावन् मदनज्वरः। इयं काचित् बालिका अस्ति, तस्याः अङ्गानि शिरीषपुष्पाणि इव कोमलानि सन्ति। इयं शिरीषमृद्वङ्गी क्व, तथैव कठोरः मदनज्वरः क्व। अत्रापि विषयद्वयं वर्णितमस्ति। उभयत्रापि क्व शब्दस्य प्रयोगः कृतः अस्ति, न तु कुत्र शब्दस्य प्रयोगः। किमर्थं? महत् अन्तरं वक्तुम् इच्छति, तदा एव विषमालङ्कारः सिद्धः भवति। अतः महत् अन्तरं ज्ञापयितुं क्व शब्दस्य प्रयोगः। चारुदेवशास्त्रिणः लिखन्ति, द्वौ कौ महदन्तरं सूचयतः। तत्कस्मात् इति चेत्, यदि प्रश्नः क्रियते तत्कस्मात् इति चेत्, व्यवहारे परतन्त्राः वयं न स्वतन्त्राः। चारुदेवशास्त्रिणः लिखन्ति, व्यवहारविषये वयं तु परतन्त्राः न स्वतन्त्राः। वयं स्वतन्त्रतया तथा प्रयोगं कर्तुं न शक्नुमः। अन्यैः प्रयोगः कृतः अस्ति वा इति परिशीलनं कुर्मः। अन्यैः प्रयोगः कृतः न दृश्यते, तदर्थं वयमेव स्वतन्त्रतया प्रयोक्तुं न शक्नुमः। तस्मात् कारणात् क्व इति प्रयोगः एव श्रेयसे। अतः कुत्र इति शब्दं परित्यज्य एतादृशप्रसङ्गेषु विषयद्वयमस्ति। सः महान् जनः क्व, अल्पः अहं क्व इत्येव प्रयोगः करणीयः। सः कुत्र अहं कुत्र इत्यस्य प्रयोगः न करणीयः। अग्रिमं वाक्यमस्ति, कुत्र शब्दः इदानीम् आगतः अस्ति, तस्यैव अनुवर्तनं करोति ग्रन्थकारः। कुत्र कुत्र शक्यं तत्र सर्वत्र अहं संस्कृतेन वदामि। कश्चन प्रश्नं करोति, भवान् कुत्र कुत्र संस्कृतेन वदति? गृहे संस्कृतेन वदति, अहम् अङ्गीकरोमि। अन्यत्र कुत्र कुत्र संस्कृतेन वदति इति प्रश्नं करोति सः। तदा एषः उत्तरं वदन् अस्ति, कुत्र कुत्र शक्यं तत्र सर्वत्र अहं संस्कृतेन वदामि। किन्तु एवं न वक्तव्यम्। यत्र यत्र शक्यं तत्र सर्वत्र संस्कृतेन वदामि इति प्रयोक्तव्यम्। यत्तत् शब्दाभ्यां, यत् शब्दः तत् शब्दः, ताभ्यां शब्दाभ्यां यः अर्थः अवगम्यते तं द्योतयितुम् इच्छति वक्ता। अहं यत्र यत्र गच्छामि तत्र तत्र संस्कृतेन वदामि इति वक्तुम् इच्छति सः। यच्छब्दस्थाने किं शब्दः प्रयुक्तः अस्ति तेन, कुत्र कुत्र गच्छामि तत्र सर्वत्र इति वाक्यप्रयोगः कृतः अस्ति। अयं प्रयोगः अपेक्षितम् अर्थं न अवगमयति। अधिकरणजिज्ञासायां कुत्र इत्येतत् प्रयुज्यते। कुत्र इत्यस्य प्रयोगः कदा क्रियते? यत्र अधिकरणस्य जिज्ञासा अस्ति। भवतः गृहं कुत्र? प्रश्नं करोमि। मम गृहं मङ्गळूरुनगरे अस्ति। मम गृहस्य निमित्तं मङ्गळूरुनगरम् इत्येतत् अधिकरणम् अस्ति। भवतः गृहं कुत्र इति यः पृच्छति
तस्य जिज्ञासा का अस्ति इति चेत् अधिकरणवाचक अधिकरणं किम् इति ज्ञातुं तस्य इच्छा अस्ति। अतः अधिकरणजिज्ञासायां कुत्र इत्येतत् प्रयुज्यते। अत्र तादृशी जिज्ञासा नास्ति। कस्मिन् कस्मिन् अधिकरणे भवान् संस्कृतं वदति, अहं संस्कृतं वदामि, तथा सः वक्तुं न इष्टवान्। इत्युक्ते यत्र शब्द यत्र यत्र गच्छामि तत्र संस्कृतेन वदामि, तत्र सर्वत्र। अतः अत्र यच्छब्दः एव प्रयोक्तव्यः। इत्युक्ते अधिकरणस्य जिज्ञासा इति नास्ति। अहं यत्र यत्र गच्छामि तत्र सर्वत्र संस्कृतेन वदामि। कुत्र कुत्र गच्छामि इति नास्ति। कुत्र इत्यस्य प्रयोगः तदा एव क्रियते यदा अधिकरणस्य जिज्ञासा अस्ति, अधिकरणं ज्ञातुम् इच्छन् कुत्र इति शब्दस्य प्रयोगं करोति। उत्तरं यदा कथयन् अस्ति सः एषः यत्र यत्र गच्छामि तत्र संस्कृतेन वदामि इति वदन् अस्ति। अतः अत्र यत्र इत्यस्य एव प्रयोगः करणीयः, न तु कुत्र कुत्र गच्छामि इति प्रयोगः न करणीयः। इत्युक्ते कुत्र कुत्र गच्छामि इति वदन् अस्ति चेत् कुत्र कुत्र गच्छामि इति वाक्यमेव प्रश्नरूपं भवति। अहं कुत्र कुत्र गच्छामि, अत्र तु तद् न अपेक्षितः। यच्छब्दः तथैव तच्छब्दः, द्वयोरपि प्रयोगः आवश्यकः। यत्र गच्छामि तत्र वदामि। कुत्र इति पृच्छति चेत् तत्र पुनः तत् शब्दस्य आवश्यकता, तत्र इति शब्दस्य आवश्यकता अस्ति इति नास्ति। भवान् कुत्र गच्छति तावदेव। किन्तु यत्र इति वदति चेत् अहं यत्र गच्छामि, यत्र इति शब्दः तत्र शब्दसापेक्षः एव भवति। तत्र शब्दः अपि वक्तव्यः भवति तत्र। अतः अनयोर्मध्ये भेदः अस्ति। अहं कुत्र कुत्र गच्छामि तत्र संस्कृतेन वदामि इति न वक्तव्यं। यत्र यत्र गच्छामि तत्र संस्कृतेन वदामि। यत्र यत्र गच्छसि पश्य तत्र संस्कृतम् इति वयं गीतं गायामः। अग्रिमं वाक्यं शुद्धिकौमुदी पुस्तके 68तमं पृष्ठं प्रथमं वाक्यमस्ति। काया वाचा मनसा अहं देशसेवां करोमि। अहं देशसेवां करोमि। त्रिकरणपूर्वकम् इति कदाचित् वदन्ति। कथं करोमि इति चेत् काया वाचा मनसा करोमि। दोषः किं वक्तव्यं तर्हि? कायेन कायेन वाचा मनसा इति प्रयोक्तव्यम्। किमर्थम् इति चेत् काया इति रूपम् असाधु। देहपर्यायः कायशब्दः पुंसि शरीरं देहः इत्यर्थे अन्यः शब्दः अस्ति कायः। पुल्लिङ्गः शब्दः सः अस्ति। सः अकारान्तः। तस्मात् तृतीया विभक्तौ तस्य रूपं भवति कायेन। वाचा इत्यत्र तु वाक् शब्दः, तस्य तृतीया विभक्तेः एकवचनरूपं भवति वाचा। अनन्तरम् अस्ति मनसा इति, तत्र मनस् शब्दः, तस्य तृतीया विभक्ति एकवचनरूपं भवति मनसा। वाचा मनसा उभयत्रापि तृतीया विभक्ति अस्ति। कायशब्दस्यापि तृतीया विभक्तिरेव भवेत्। तृतीया विभक्तौ एकवचने रूपं तु भवति कायेन। अतः काया इति प्रयोगः भ्रान्त्या एव। प्रसिद्धं श्लोकं वयं भगवतः पुरतः वदामः एव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। तस्मिन्नपि श्लोके स्पष्टतया कायेन वाचा मनसा इत्येव प्रयोगः कृतः अस्ति। किन्तु अस्माकं मातृभाषासु प्रायेण काया वाचा मनसा इति प्रयोगः क्रियते। अस्माकं मातृभाषायां तु अवश्यं क्रियते।
तस्मात् कारणात् भ्रमवशात् वयमपि काया वाचा मनसा देशसेवां करोमि इति प्रयोगं कुर्मः, किन्तु तथा प्रयोगः न करणीयः। कायेन वाचा मनसा अहं देशसेवां करोमि इति शुद्धस्य वाक्यस्य एव प्रयोगः करणीयः। एतावता अद्यतनं पाठं समापयामि। नमो नमः।